वेलकम टू ईपीजी पाठशाला ईपीजी पाठशाला प्रति स्वागतं व्याहरामि। मम नाम रेविल्ल वेंकटरामकृष्णशास्त्री। अहं हैदराबाद विश्वविद्यालये आचार्यत्वेन कार्यं करोमि। अस्मिन् पाठे लघुशब्देन्दुशेखरे हल्सन्धौ अनुनासिक अनुस्वार विधीन् अधिकृत्य पाठयामि। तत्र मुख्यांशाः यरः अनुनासिक विधानं, मोनुस्वारः इति मकारस्य अनुस्वार विधिः, अनन्तरम् अपदान्तयोः नकारमकारयोः अनुस्वार विधिः, अनन्तरं मकारस्य मकार एव विधीयते इत्युक्तिः। एवं अनुनासिक अनुस्वार विधीन् अधिकृत्य अस्मिन् पाठयामि। तत्रादौ अनुनासिक विधानम् उच्यते। इरोनुनासिके अनुनासिको वा इति सूत्रम्। यरः अनुनासिके अनुनासिकः वा इति पदच्छेदः। न पदान्तात् टोरणाम् इति सूत्रात् पदान्तात् इत्यनुवर्तते। तच्च षष्ठ्यन्ततया विपरिणम्यते। तथा च पदान्तस्य यरः अनुनासिके परे अनुनासिकः वा स्यात् इति सूत्रार्थः। नेक्स्ट, एतन्मुरारिः इति उदाहरणम्। एतद् मुरारिः इति स्थिते अत्र पदान्तस्य दकारस्य अनुनासिके परे, तत्र अनुनासिकः मकारः अस्ति, अतः अनुनासिके मकारे परे स्थानतः आन्तर्यात् तवर्गीयः अनुनासिकः नकारः विकल्पेन भवति। तथा च दकारस्थाने नकारे कृते एतन्मुरारिः इति रूपं भवति। पक्षे अनुनासिक आदेश अभावपक्षे एतद् मुरारिः इति रूपं भवति। अत्र सूत्रे पदान्तात् इत्यनुवर्च्य षष्ठ्यन्ततया विपरिणमय्य पदान्तस्य यरः अनुनासिकः विहितः। तथा पंचम्यन्त अनुवृत्तिं स्वीकृत्य षष्ठ्यन्ततया विपरिणामे किं प्रयोजनम् इत्युक्तौ तत्र शङ्खध्मः ब्रध्नः इत्यादौ अपदान्तस्य धातुगतधकारस्य अनुनासिके परे अनुनासिकादेश निवारणार्थं पदान्तात् इति पंचम्यन्तं पदान्तस्य इति षष्ठ्यन्ततया विपरिणम्यते। अन्यथा शङ्खध्मः इत्यत्र धकारस्य मकारे अनुनासिके परे नकारादेशः प्रसज्येत। एवं ब्रध्नः इत्यत्र नकारे परे धातुगतधकारस्यापि अनुनासिकादेशः प्रसज्येत। अतः पदान्तस्य इत्यावश्यकम्। एवं प्रत्यये भाषायां नित्यमिति वार्तिकम् उत्तरत्र आगमिष्यति। तत्रापि पदान्तस्य इति अनुवृत्तिः आवश्यकी। तत्र पदान्तस्य इत्यस्य प्रयोजनं वेद्मि बध्नाति इत्येतद्वयम्। तत्रापि पदान्तस्यैव यरः नित्यम् अनुनासिक विधानेन वेद्मि इत्यत्र दकारस्य अनुनासिके मकारे परे बध्नाति इत्यत्र धकारस्य अनुनासिके नकारे परे च प्रसक्तः अनुनासिकादेशः अनेन वार्यते। पदान्तस्य इत्युक्तत्वात् वार्यते। कुत इति चेत् तयोः अपदान्तत्वात्। अन्यथा तत्रापि अनुनासिकादेशः प्रसज्येत। अतः अस्मिन् सूत्रे नाम एरोनुनासिके अनुनासिको वा इति सूत्रे प्रत्यये भाषायां नित्यम् इति वार्तिके उभयत्रापि पदान्तस्य इत्यावश्यकम्। अतः पदान्तात् इति पंचम्यन्तम् अनुवृत्य षष्ठ्यन्ततया विपरिणामं कृत्वा अन्वयन्ति। ननु
चतुर्मुखः इत्यत्र पदान्तस्य यरः रेफस्य अनुनासिके मकारे परे अनेन सूत्रेण नाम यरोनुनासिके अनुनासिको वा इति सूत्रेण अनुनासिकः स्थानत आन्तर्यात् नकारः प्राप्नोति इति चेत् अत्र एवं समाधानम् उच्यते दीक्षितैः। स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे एतद् इत्यादौ चरितार्थोऽयं विधिः स्थानमात्रान्तरतमवति रेफे न प्रवर्तते इति बोध्यम् इत्युक्तम्। तत्र एतन्मुरारिः इत्यत्र एतद् मुरारिः इति स्थिते दकारस्य मकारे अनुनासिके परे दकारस्थाने अनुनासिकः भवति। स च अनुनासिकः तवर्गीयः नकारः भवति। सः नकारः स्पृष्टं प्रयत्नं स्पर्शानाम् इत्युक्त्या स्पृष्टप्रयत्नकः। एवं लुतुलसानां दन्ताः इत्युक्तरीत्या दन्तस्थानीयः दन्त्यः। एवं दकारस्य नकारः स्थानेन प्रयत्नेन च अन्तरतमः। अतः स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे दकारे विषये चरितार्थः अयं विधिः। तथा स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे चरितार्थः अयं विधिः केवलं स्थानमात्रान्तरतमवति रेफे न प्रवर्तते। तत्र रेफः मूर्धन्यः नकारः मूर्धन्यः। एवं रेफ नकारयोः स्थानतः आन्तर्यं संभवति न तु प्रयत्नतः। कुत इति चेत् तत्र रेफस्य स्पृष्टं प्रयत्नं स्पर्शानाम् एष स्पृष्टमन्तस्थानाम् इत्युक्त्या रेफस्य एष स्पृष्टप्रयत्नः। एवं नकारस्य स्पर्शत्वात् स्पर्शः प्रयत्नः स्पृष्टं प्रयत्नं स्पर्शानाम् इत्युक्तेः स्पर्शं प्रयत्नम्। अतः प्रयत्नेन आन्तर्यं नास्ति, केवलं स्थानतः आन्तर्यता एव वर्तते। अतः स्थानमात्रान्तरतमवति रेफे अयं विधिः न प्रवर्तते इत्युक्तम्। अत्र स्पर्शे चरितार्थ इत्यत्र स्पर्शग्रहणं वलयोरपि उपलक्षणं। कथमिति चेत् कमल मुरारिः वृक्षौ नेता इत्यादौ स्थानप्रयत्नाभ्याम् अन्तरतमयोः वलयोरपि चारितार्थ्येन स्पर्शे इति वलयोरप्युपलक्षणम् इत्युक्तम्। वस्तुतस्तु न पदान्ता परे अणः सन्ति इति भाष्येण वृक्षौ इत्यादीनाम् अनभिधानमेव। मूले स्पर्शे चरितार्थ इति समाधानं जातिपक्षाश्रयणेन उक्तं। तत्र प्रतिलक्ष्यं लक्षणोपप्लवस्य अभावेन स्पर्शे चरितार्थत्वं युज्यते। किन्तु व्यक्तिपक्षे प्रतिलक्ष्यं लक्षणोपप्लवः इति न्यायेन चतुर्मुखः इति लक्ष्यविषयकतया उपप्लुतस्य लक्षणस्य चारितार्थ्याभावेन तत्सामर्थ्यात् रेफस्य अनुनासिकादेशः दुर्वारः स्यात् इति चेत् अत्र एवं समाधेयम्। व्यक्तिपक्षेपि तादृशव्यक्तौ चरितार्थस्य एतद्व्यक्तिविषयतया उपप्लव एव न इति बोध्यम्। अर्थात् स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे तादृशशक्तौ नाम स्वानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे चरितार्थस्य सूत्रस्य एतद्व्यक्तिविषयतया नाम रेफविषयतया न उपप्लवः इति भावः। स्पष्टं चेदं युको एणचि इति सूत्रे कयटे। स्थानेन्तरतमः इति सूत्रे पक्षद्वयं वर्तते। तत्र स्थाने अन्तरतमे इति
सप्तम्यन्तपाठः स्थानेन्तरतमः इति प्रथमान्तपाठश्च स्थानेन्तरतम उरण्रपरः इति अष्टाध्यायी संहितापाठे स्थानेन्तरतमे इति सप्तम्यन्तपाठः स्थाने अन्तरतमः इति प्रथमान्तपाठोऽपि कर्तुं शक्यते। सप्तम्यन्तपाठे षष्ठी स्थाने योगा इति सूत्रात् षष्ठी इत्यनुवर्तते। तिष्ठति अस्मिन् आदेशः इति अधिकरणव्युत्पत्त्या स्थानशब्दस्य स्थानिनि इत्यर्थः। तथा च आदेशस्य अन्तरतमे स्थानिनि षष्ठी उपसंहर्तव्या इति तदर्थः। यत्रैव षष्ठी तत्र आदेश इति प्रकृतिः नियुम्यते। प्रथमान्तपक्षे तु अन्तरतमः आदेशः भवति इति आदेशः नियम्यते। स्पष्टं चेदं भाष्यप्रदीपयोः। सप्तम्यन्तपाठे समन्वयः एवं वक्तव्यः। हिरोनुनासिके अनुनासिको वा इत्यत्र एतद् स्थानेन्तरतमे इत्युपस्थितौ अनुनासिकान्तरतमे स्थानिनि यरि षष्ठ्याः उपसंहारेण अनन्तरतमस्थानिनां व्यावृत्तिः। तथा च स्थानप्रयत्नाभ्याम् अन्तरतमे स्थानिनि एतन्मुरारिः इत्यादौ चारितार्जेन केवलं स्थानमात्रेण अन्तरतमे रेफे अयं विधिः न प्रवर्तते इति चतुर्मुखः इत्यत्र न अनुनासिकप्रवृत्तिः। जातिपक्षे तु लक्ष्यभेदेन लक्षणभेदाभावात् इदं स्परिशे चरितार्थ इति वचनं संगच्छते। व्यक्तिपक्षे अपि स्थानप्रयत्नाभ्याम् अन्तरतमे स्परिशे चरितार्थस्य स्थानमात्रेण अन्तरतमरेफात्मकव्यक्तिविषयतया उपप्लव एव न भवति इति भावः। सप्तम्यन्तपाठे स्थानप्रयत्नाभ्याम् उभाभ्याम् अन्तरतमे स्थानिनि यरि षष्ठ्याः उपसंहारात् इति तदर्थः। प्रथमान्तपाठे दोषः एवं भवति। प्रसंगे सति सदृशतमः आदेशः इत्यर्थलाभेन यत्र स्थानप्रयत्नाभ्याम् अन्तरतमः उपलभ्यते तत्र स एव भवति। नो चेत् स्थानतः अन्तरतमः एव भवति। नो चेत् स्थानतः अन्तरतम एव भवति इति चतुर्मुखः इत्यादौ दोषो दुर्वारः एव। कुत इति चेत् तत्र एतन्मुरारिः इत्यादौ स्थानप्रयत्नाभ्याम् अन्तरतमः अनुनासिकः उपलब्धः नकारः उपलब्धः। अतः तत्र एतन्मुरारिः इति रूपं भवति। चतुर्मुखः इत्यत्र रेफस्य स्थानतः अन्तरतमः नकारः उपलभ्यते। अतः स्थानप्रयत्नाभ्याम् उभाभ्याम् अन्तरतमः यत्र उपलभ्यते तत्र स एव भवति। यत्र तथा न उपलब्धिः तत्र स्थानतः आन्तर्यात् यद्भवति तदेव भवति। नाम चतुर्मुखः इत्यत्र रेफस्य स्थानतः आन्तर्यात् नकारः आदेशः दुर्वारः भवति। अतः सप्तम्यन्तपाठः दीक्षितेन आश्रितः। एतद् दोषनिवारणार्थमेव दीक्षितेन सप्तम्यन्तपाठः आश्रितः। इदानीं तत्र सप्तम्यन्तपाठे दोष इति कृत्वा प्रथमान्तपाठ एव स्वीकर्तव्यः इति सिद्धान्तपक्षम् उपपादयति। सप्तम्यन्तपाठे अन्तरतमे स्थानिनि आदेशः इति अनन्तरतमानां स्थानिनां व्यावृत्तौ इकोयणचि इत्यादौ अन्तरतमे हर्स्वे दध्यत्र इत्यादौ चरितार्थस्य यणादेशस्य अनन्तरतमे दीर्घे अप्रवृत्या शुद्ध्युपास्यः इत्यादि न सिद्ध्येत्। तत्र सप्तम्यन्तपाठे
अंतरतमे स्थानिनि आदेशः इत्यर्थात् तत्र दध्यत्र इत्यत्र सर्वतः अंतरतमे हरस्वे चरितार्थः युको एणचि इति सूत्रं चरितार्थं भवति। तथा दध्यत्र इत्यत्र तथा चरितार्थस्य एणादेशस्य सुधी उपास्यः इत्यत्र दीर्घे अनन्तरतमे अप्रवृत्त्या सुध्युपास्यः इति रूपं न सिद्ध्येत्। तथा च स्थानेऽन्तरतमसूत्रे सप्तम्यन्तपाठस्य भाष्यकृता दूषितत्वेन एतद्युक्तेः उक्तिसम्भव एव न। अतः सप्तम्यन्तपाठः न स्वीकार्यः, प्रथमान्तपाठ एव स्वीकार्यः। ननु प्रथमान्तपाठस्वीकारे दोषः उक्तः खलु इति चेत् भाष्ये सप्तम्यन्तपाठस्य दूषितत्वेन प्रथमान्तपाठ एव स्वीकार्यः। तथा सति चतुर्मुखः इत्यत्र अनुनासिकादेशः दुर्वारः स्यात् इति पूर्वमेव उक्तम् इति चेत् तत्र इदं समाधानम्। अनुस्वारस्य ययि परसवर्णः इति सूत्रात् सवर्णग्रहणम् अपकृष्य सवर्णः अनुनासिकः भवति इत्यर्थात् न दोषः। कुत इति चेत् रेफस्य सवर्णस्यैव अभावात्। तदुक्तं भाष्ये रेफे अनुनासिकपरसवर्णयोः, तदुक्तं भाष्ये रेफे अनुनासिकपरसवर्णत्वयोः प्रतिषेधो वक्तव्यः न वक्तव्यः, रेफोष्मणां सवर्णाः न सन्ति इति। अतः रेफस्य सवर्ण एव न भवति इति कृत्वा रेफस्य स्थाने नकारादेश एव न भवति। अतः सवर्णानुग्रहणेनैव, अतः सवर्णग्रहण अनुवृत्त्यैव चतुर्मुखः इत्यत्र अनुनासिकादेशः वारणीयः, न तु सप्तम्यन्तपाठाश्रयणेन इति सिद्धान्तः पक्षः। अतः चतुर्मुखः इत्यत्र न कोऽपि दोषः भवति। अनन्तरं प्रत्यये भाषायां नित्यम् इति वार्तिकमुक्तं। तत्र यरः पदान्तस्य प्रत्यये अनुनासिके परे अनुनासिकः भाषायां नित्यं स्यात् इति वार्तिकार्थः फलति। चिन्मयम् इत्युदाहरणम्। अत्र स्वार्थिकः तत्प्रकृतिवचने इति मयट् प्रत्ययः, तत्र तदिति वाक्यभेदेन क्वचित् प्राचुर्यरूपप्रकृतवचन अभावेपि मयट् भवति। अतएव चिन्मयं ब्रह्म इति सामानाधिकर्ण्यम् उपपद्यते। अत्र चित्मयम् इति स्थिते प्रत्यये भाषायां नित्यम् इत्यनेन तकारस्य नित्यम् अनुनासिके नकारे चिन्मयम् इति रूपं सिद्ध्यति। चिन्मात्रम् इति तु क्वचित् अपपाठः। मात्रच प्रत्ययस्य अत्र उपपत्त्यभावात् प्रमाणे द्वयसज इत्यत्र प्रमाणपदेन परिच्छेदकमात्रस्य ग्रहणात् चिच्छब्दस्य परिच्छेदकत्ववाचित्वाभावेन मात्रचः अप्रवृत्तेः अनुपपत्तिः। चिन्मात्रम् इति प्रयोगस्तु साधुरेव। कुत इति चेत् एवार्धकमात्रशब्देन मयूरव्यंसकादिषु समासस्य स्वीकारात् चिन्मात्रम् इति साधुरेव भवति। ननु मदोदग्राः ककुद्मन्तः इति प्रयोगः कथं संगच्छते इति प्रश्नः। तत्र समाधानम् उच्यते मदोदग्राः ककुद्मन्तः इति तु यवादिगणे दकारनिपातनात् संगच्छते। यवादिगणे ककुद्मान् इति प्रकृतिप्रत्ययसमुदायः पठ्यते इति मतेन इदं समाधानं। ककुदिति प्रकृतिमात्रस्य पाठः इति मते तु तसौ मत्वर्धे इति सूत्रे तकारात् पूर्वं दकारस्य पाठात् दान्तस्य
भत्वात् न दोषः। दकार पाठात् दान्तस्य भसंज्ञा भवति। आकडाराद् एका संज्ञा इत्युक्तत्वात् भत्वे पदत्वं न भवति। अतः तसौ मत्वर्धे इत्यनेन भत्वात् पदत्वाभावात् पदान्तस्य अनुनासिकविधानात् अत्र अनुनासिकः न प्राप्नोति। अतः मदोदग्राह्ककुद्मन्तः इति साधुरेव भवति। एवञ्च अनुनासिकविधाने इरोनुनासिको अनुनासिको वा यरः इरोनुनासिके अनुनासिको वा इति सूत्रेण पदान्तस्य यरः अनुनासिकः विहितः। अयम् अनुनासिकः स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे एव भवति। रेफोष्मणां सवर्णाभावात् तत्र अनुनासिक एव न प्रवर्तते। अस्मिन् सूत्रे सवर्णग्रहण अनुवृत्त्या चतुर्मुखः इत्यत्र अनुनासिकादेशः निवार्यते। एवं वृक्षव इत्यादीनाम् अनभिधानमुक्तम्। एवञ्च स्थानप्रयत्नाभ्याम् अन्तरतमे स्पर्शे एव अनुनासिकः भवति इति स्वरसतः उपपद्यते। किञ्च तत्र पदान्तस्य इत्यनुवृत्तेः तत्र पदान्तस्यैव यरः अनुनासिकः भवति। एवं धातुगत यरः पदान्तत्वाभावात् बध्नाति इत्यादौ अनुनासिकः न प्रवर्तते इत्यपि उक्तम्। अथ अनुस्वारविधानम् उच्यते। तत्र मोनुस्वारः इति सूत्रम्। महा अनुस्वारः इति पदविभागः पदस्य इत्यधिकृतं। महा इति तस्य विशेषणं। येन विधिस्तदन्तस्य इति तदन्तविधिः। तथा च मान्तस्य पदस्य इत्यर्थः। हलि सर्वेषाम् इत्यतः हलि इत्यनुवर्तते। तथा च मान्तस्य पदस्य अनुस्वारः स्यात् हलिपरे इति सूत्रार्थः। षष्ठीनिर्दिष्टत्वात् अलोन्त्यस्य इति परिभाषया अन्त्यस्य अलः मकारस्य अनुस्वारः भवति। उदाहरणं हरिं वन्दे इति स्थिते मान्तस्य पदस्य अनुस्वारः स्याद् हलि इति साधारणतया वृत्तिः उच्यते। इदानीं मान्त पदान्तस्य मकारस्य वकारे हलिपरे अनेन सूत्रेण अनुस्वारे हरिं वन्दे इति रूपं भवति। हलि इत्युक्तेः रामम् आश्रय इत्यादौ अचिपरतः मकारस्य अनुस्वारः न भवति। इदमन्यतु अनुस्वारविधायकं सूत्रं नश्चापदान्तस्य झलि। नः च अपदान्तस्य झलि इति पदच्छेदः। मोनुस्वारः इति सूत्रात् महा अनुस्वारः इति अनुवर्तते। महा नः इति षष्ठ्यन्ते पदे। झलि इत्युक्तेः हलि इति न अनुवर्तते। तथा च नस्य मस्य च अपदान्तस्य झलि अनुस्वारः स्यात् इति सूत्रार्थः फलते। उदाहरणं यशांसि। यशस् शब्दात् प्रथमा बहुवचने जसि प्रचये तस्य जशसोऽसिः इति स्यादेशे अनुबन्धलोपे यशस् इति स्थिते नपुंसकस्य झलचः इति सूत्रेण नुमागमे यशंस् इति जाते शान्तमहतः संयोगस्य इति सूत्रेण शान्तसंयोगात् पूर्वस्य उपधायाः अकारस्य दीर्घे। अनेन सूत्रेण अपदान्तस्य नकारस्य अनुस्वारे यशांसि इति रूपं भवति। तत्र यशंस् अथवा यशांस् इत्यस्य
पदत्वं न भवति। यशांसि इति समुदायस्य सुप्तिगन्तं पदम् इत्यनेन पदसंज्ञा वर्तते, किन्तु केवलं यशशब्दस्य परिणतस्य यशांस इत्यस्य पदत्वं नास्ति। अतः एतत् अपदं भवति। अपदान्तस्य नकारस्य अत्र विद्यमानस्य नकारस्य अपदान्तत्वं वर्तते। अतः अस्य नकारस्य अनेन सूत्रेण अनुस्वारे यशांसीत् रूपं भवति। आक्रम्स्यते इति अन्यद् उदाहरणम्। आङ् पूर्वात् क्रमेः लृटि आङ् उद्गमने इति तङि स्यप्रत्यये आक्रम्स्यते इति जाते अनेन सूत्रेण अपदान्तस्य मकारस्य अनुस्वारे आक्रम्स्यते इति रूपं भवति। अत्रापि आङ् पूर्वात् क्रम् धातोः पदत्वं नास्ति। अतः अत्र विद्यमानस्य मकारस्य अपदान्तत्वं वर्तते। अतः अपदान्तस्य मकारस्य अनेन सूत्रेण अनुस्वारः भवति, आक्रम्स्यते इति सिद्ध्यति। अत्र पदसार्थ किमुच्यते? झलि इत्युक्तेः नम्यते इत्यत्र मकारस्य अनुस्वारो न भवति। अत्रापि नम् इति धातुः अनन्तरं या ते इति प्रत्ययौ तत्र मकारस्य अपदान्तत्वं वर्तते, परन्तु तत्र यकारः परवर्तिनी वर्तते। अतः झल्परकत्वं नास्ति इति कृत्वा मकारस्य अनुस्वारः न भवति। एवमेव अपदान्तस्य इत्युक्तेः राजन् पाहि इत्यत्र नकारस्य अनुस्वारो न स्यात्। कुत इति चेत् राजन् इति संबोधन प्रथमा विभक्त्यन्तं पदम्। अतः अत्र विद्यमानस्य नकारस्य पदान्तत्वमेव वर्तते, अपदान्तत्वं नास्ति। अतः नकारस्य अनेन सूत्रेण अनुस्वारः न भवति। अनन्तरम् इतः पूर्वम् अनुनासिकविधानम् एवम् अनुस्वारविधानमप्युक्तम्। इदानीं मकारस्य मकार एव विधीयते केनचित् सूत्रेण, तदुच्यते मोराजि समः क्वौ इति सूत्रम्। महा राजि समः क्वौ इति पदच्छेदः। क्वाविति क्विप्रत्ययैकदेशस्य किवि इत्यस्य सप्तम्यन्तं। तथा च प्रत्ययग्रहणे तदन्तस्यापि ग्रहणमिति परिभाषया तदन्तग्रहणेन क्विबन्ते इत्यर्थो लभ्यते। राजि इति राजृदीप्तौ इति धातोः सप्तम्यन्तनिर्देशः। महा इति प्रथमान्तं, समः इति अवयवषष्ठ्यन्तं पदम्। मोनुस्वारः इत्यस्मात् सूत्रात् महा इति षष्ठ्यन्तं पदम् अनुवर्तते। अस्मिन् सूत्रे महा इति प्रथमान्तं वर्तते। मोनुस्वारः इत्यतः महा इति अनुवृत्तं षष्ठ्यन्तं पदम्। तथा च समः अवयवस्य मकारस्य महा एव स्यात् इति सूत्रार्थः। मकारस्य मोनुस्वारः इत्यनेन अनुस्वारः प्रसज्येत। अतः तदनुस्वार निवृत्त्यर्थम् अत्र मकारस्य मकार एव विधीयते। अतएव उक्तं मकारस्य मकारादेश विधानम् अनुस्वार निवृत्त्यर्थम् इति। सम्राट् इत्युदाहरणम्। अत्र राट् इति राजृधातोः क्विबन्तं रूपम्। अतः तस्मिन् परे मोराजि समः क्वौ इति सूत्रं खलु, तत्र क्विबन्ते राजतौ परे इत्युक्तम्। अतः राट् इति राजधातोः क्विबन्तं रूपं। तस्मिन् परतः मोनुस्वारः इति सूत्रेण सम् इत्यत्र विद्यमानस्य मकारस्य
अनुस्वारः प्राप्तः। तम् अनुस्वारं बाधित्वा अनेन सूत्रेण मकारस्य पुनः मकार एव आदेशः भवति। तथा सति सम्राट् इत्येव रूपं भवति। अत्र मविधाने नाम मकारस्य मकारविधाने को विशेषः इति चेत् उच्यते। अत्र अनुस्वारः न इति निषेधादेव सिद्धौ मस्य महा इत्युक्तिः हेमपरे वा इत्येतत् सूत्रविषयके प्रशामुह्वलयति इत्यादौ मोनोधातोः इति नत्वबाधनार्था। नाम प्रशामुह्वलयति इति वर्तते, तत्र प्रशाम् इत्यत्र मकारः वर्तते। हेमपरे वा मपरे हकारे परे मस्य मयेव स्याद्वा इत्युक्तं। तत्र हकारे परे मकारस्य मकार एव विधीयते। यद्यत्र मकारस्य अनुस्वारः न इत्युच्यते तर्हि हेमपरे वा इति सूत्रेपि न इत्यनुवृत्य तन्निषेधः स्यात्, नाम अनुस्वारनिषेधः स्यात्। अव्यवहितस्य मोनुस्वारः इति अनुस्वारस्यैव बाधकः स्यात्, न तु मोनोधातोः इति प्राप्तस्य नत्वस्य। कुत इति चेत् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायात् अनन्तरस्य मोनुस्वारः इति विहितस्य अनुस्वारस्यैव बाधकः भवति, न तु व्यवहितस्य मोनोधातोः इति नत्वस्य। अतः मस्य मयेव स्यात् इत्युक्तं। तथा सति हेमपरे वा इति सूत्रेपि मस्य मयेव आदेशः स्यात्। तदानीं मोनोधातोः इति सूत्रेण नत्वमपि तत्र वार्यते। ध्वनितं चेदम् एतदोन् अमोमश् इति सूत्रयोः भाष्ये। तत्र च मकारस्य मकारवचनसामर्थ्यात् अनुस्वारादयो न भवन्ति इत्युक्तं। तत्र आदिपदेन पूर्वोक्तः अर्थः सः न इत्युक्ते मोनोधातोः इति नत्वबाधनं न भवति, अतः मस्य महा एव विधीयते इति पूर्वोक्तः एतादृशः अर्थः तेन ध्वन्यते। अनन्तरं सूत्रं हे मपरे वा इति। हे मपरे वा इति पदच्छेदः। महापरः यस्मात् इति पंचम्यर्थ बहुव्रीहिः। हकारे परे मकारस्य अनुस्वार प्रवृत्त्या मोनुस्वारः इति सूत्रेण। मात्परस्य हकारस्य असंभवात् पंचमी तत्पुरुषः न भवति, अतः महापरः यस्मात् इति पंचम्यर्थ बहुव्रीहिः स्वीकृतः। मात्परः मपरः इति पंचमी तत्पुरुषः न स्वीकृतः। कुत इति चेत् मकारात् परस्य हकारस्य असंभवात्। मोनुस्वारः इत्यतः महा इति षष्ठ्यन्तं पदमनुवर्तते। मोराजि समः क्वौ इत्यतः महा इति प्रथमान्तम् अनुवर्तते। एवञ्च हकारे परे मस्य मयेव स्याद्वा इति सूत्रार्थः। हकारे परे मकारस्य मकार एव स्यात् इति सूत्रार्थः फलति। अत्र उदाहरणं किं ह्मलयति। अत्र ह्मलयति इत्यत्र मपरे हकारे परे विकल्पेन मोनुस्वारः इति सूत्रेण प्राप्तम् अनुस्वारं बाधित्वा
अनेन सूत्रेण विकल्पेन मकारस्य मकारादेशे किं हलयति इति रूपं भवति। अस्य वैकल्पिकत्वात् एतद् अभावपक्षे मोनुस्वारः इत्यनेन अनुस्वारे किं हलयति इति रूपं भवति। इत्थञ्च इरोनुनासिके अनुनासिको वा इति सूत्रेण वैकल्पिक अनुस्वार विधिः, प्रत्यये भाषायां नित्यम् इति वार्तिकेन नित्यम् अनुनासिक विधिश्च उक्तः। तत्र अनुनासिके परे स्थानप्रयत्नाभ्याम् आन्तरतमे स्पर्शे एव अनुनासिकः भवति इति ज्ञातम्। तत्रापि प्रत्ययसम्बन्धिनि अनुनासिके परतः अनुनासिकः नित्यमेव भवति इति ज्ञातम्। किञ्च स्थानेन्तरतमः इति सूत्रे स्थानेन्तरतमे इति सप्तम्यन्तपाठः, स्थानेन्तरतमः इति प्रथमान्तपाठश्च इति पक्षद्वयं वर्तते इत्युक्तं। तत्र चतुर्मुखः इत्यत्र अनुनासिकवारणार्थं दीक्षितैः सप्तम्यन्तपाठः आश्रितः, परन्तु भाष्ये सप्तम्यन्तपाठस्य दूषितत्वात् प्रथमान्तपाठ एव युक्तः इति नागेशमहाशयेन सिद्धान्तितः। तर्हि चतुर्मुखः इत्यत्र दोषवारणं कथमिति चेत् इरोनुनासिके अनुनासिको वा इति सूत्रे सवर्णग्रहणम् अनुवर्च्य सवर्णः अनुनासिकः भवति इति अर्थेन एतन्मुरारिः इत्यादौ अनुनासिकसिद्धिः भवति। चतुर्मुखः इत्यत्र रेफस्य सवर्णस्यैव अभावात् अनुनासिकप्राप्तिरेव न भवति इति तत्र दोषः निवारितः। एवं पदान्तात् इत्यनुवर्च्य पदान्तस्य इति षष्ठ्यन्ततया विपरिणम्य पदान्तस्य मकारस्य अनुस्वारः विहितः। अनन्तरं मोनुस्वारः इत्यनेन अनुस्वारः विहितः। अनन्तरं नश्चापदान्तस्य झलि इत्यनेन अपदान्तस्य नकारस्य मकारस्य च झलिबले अनुस्वारः विहितः। एवं मोराजिसमः क्वौ इत्यनेन मकारस्य मकार एव विहितः। तत्र मकारस्य अनुस्वारः न भवति इति अनुक्त्वा मकारस्य मकार एव भवति इत्युक्तौ किं प्रयोजनम् इत्युक्तौ तत्र हेमपरे वा इत्यत्र किं हलयति इत्यादौ मोनोधातोः इति सूत्रेण नकारः भवति। तं नकारं बाधितुं मकारस्य मकार एव आदेशः इत्युक्तम् इति तत्प्रयोजनमुक्तम्। एवञ्च मपरे हकारे परे मस्य विकल्पेन अनुस्वारः भवति इति हेमपरे वा इति सूत्रेण उक्तम्। एवञ्च अस्मिन् पाठे अनुनासिकविधानम् अनुस्वारविधानं च अस्माभिः ज्ञातः।